अथ रुद्रीपाठः। बोलिए शंकर भगवान की जय। अथ षडङ्न्यासः। ओम मनोजूदृजुखधामाजस्य बृहस्पतिर्जनामिमन्तानो तुवारिष्टाञ्जयगुंसामिमन्दधातु विश्वे देवास इहमादयन्तामों प्रतिष्ठ। ओम हृदयाय नमः। ओम माबोध्यग्निः समिधा जनानां प्रतिधेनुमिवायति मुखासम् जह्वा इव प्रभया मुज्जिहानाः प्रभा नभः सिस्रतेन कमच्छों शिरसे स्वाहा। ओम मूर्धानन्दिवो अरतिं पृथिव्या वैश्वानरमृत आजातमग्निं कविगुंसम्राजमतिथिं जनानामासन्नापातरञ्जनयन्त देवाः। ओम शिखायै वखट। ओम मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेन हनुवस्ताम् उरोर्वरीयो वरुणस्ते कृणोतु जयन्तं त्वानुदेवा मदन्तु। ओम कवचाय हुम्। ओम विश्वतश्चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात् संबाहुव्यान्धमति सम्पतत्रैर्द्या वा भूमि जनयन् देव एकः। ओम नेत्रत्रयाय बौखट। ओम मानस्तु केतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरे हविहुमन्तः सदमितुबाहवामहे। ओम अस्त्र्याय फट। ततः ध्यानं कुर्यात्। ओम ध्यायेन्नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसम् रत्नाकल्पोज्ज्वलांगं परशुमृगवराभीतिहस्तं प्रसन्नम् पदुमासीनं समन्तात् स्तुतुममरगणैर्व्याघ्रकृत्यं वसानम् विश्ववादियं विश्ववन्द्यं निखिलभयहरं पंचवक्त्रं त्रिनेत्रं पंचवक्त्रं त्रिनेत्रम्। ओम हरिः ओम गणानां त्वा गणपतिं हवामहे प्रियाणां त्वा प्रियपतिं हवामहे निधीनां त्वा निधिपतिं हवामहे वसो मम आहमजानि गर्भधामा त्वमजासि गर्भधाम् गायत्री दृष्टुपजागति अनुष्टुपाङ्क्त्या सह व्रेहतृष्णीहा काकुपसूचिभिः शाम्यान्तु त्वाम् द्विपादाजाश्च तुखपादास्त्रिपादाजाश्च खट्पादाः विच्छन्दाजाश्च सच्छन्दाः सूचिभिः शाम्यान्तु त्वाम् सहस्तोमाः सह छन्दस आवृताः सह प्रमारिखयाः सप्तदैव्याः पूर्वे खां पन्था मनुदृश्याधीरा अन्वालेभिरे रथियो न रश्मिन् जज्ञाग्रतो दूरमुदैति दैवान्तदु सुप्तस्य तथैवैति दूराङ्गमञ्ज्योतिखाञ्ज्योतिरेकान्तान्मे मनः शिवसङ्कल्पमस्तु।
येन कर्माण्यपसो मानि क्षीणो जजने कृण्वान् दिव्यदधे क्षुधीराः यदा पूर्वाञ्जक्षमान्ताः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यत्प्रज्ञानामुता चेतो धृतिश्च जज्योतिरान्तरमृतं प्रजासु यस्मान्नरिते किञ्चन कर्म क्रियते तन्मे मनः शिवसङ्कल्पमस्तु येनेदं भूतं भुवनं भविष्यत् परिगृहीतममृतेन सर्वम् येन यजनस्तायते सप्ताहूता तन्मे मनः शिवसङ्कल्पमस्तु यस्मिन् ऋचाः सामजजुगुंखि यस्मिन् प्रतिष्ठिता रथनां भाविवाराः यस्मिंश्चित्तगुं सर्वमोतां प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु सुखारधिरश्वा निवजन्मनुखियान्ने नीयतेभिषुभिर्वाजिन इव हृत्प्रतिष्ठां जदजिराञ्जाविष्ठां तन्मे मनः शिवसङ्कल्पमस्तु हरिः ॐ सहस्रशीरिखा पुरुषः सहस्राक्षः सहस्रपात स भूमिं सर्वदशभृतवाद्यादिष्टदशाङ्गुलं पुरुष एवेदग्गुं सर्वं यद्भूतं यच्च भाव्यम् उतामृततुपस्येषानो जदान्ने नातिरोहति एतावानस्य महिमातो जियायांश्च पुरुषः पादोऽसि अविश्वा भूतानि त्रिपादस्यामृतं देवी त्रिपादूर्ध्व उदयितपुरुषः पादोऽसि येहा भवत् पुनः ततो विभुवं व्यकरामत्साशनानशने अभिं ततो विराडजायतविराजो अधिपुरुषः स जातो अत्यर्च्यत पश्चात् भूमिमथो पुरः तस्माद् सर्वभूताः संभृतं पृखदाज्यं पशुस्ताश्चकरे वायव्यानारण्याग्राम्याश्च जे तस्माद् सर्वभूतारिचाः सामानि जजनीरे छन्दागुंसि जजनीरे तस्माद्याजुस्तस्मादजायत तस्मादश्वा अजायन्त जे केचोभयादतः गावो हजनीरे तस्माज्जाता अजावयः ताञ्जनं बर्हिर्ब्रौक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साधियारिखयश्च जे यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽसि मुखमासीद् बाहुराजन्यः कृतः ऊरुतादस्या यद्वैश्याः पतिभ्यां शूद्रो अजायत
चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं शीर्ष्णो द्यौः समवर्तत पतिभ्यां भूमिर्दिशाः श्रोत्रा तथा लोकान् आकल्पयन् यत्पुरुषेण हविखा देवा यज्ञमतन्वत वसन्तोऽस्यासीदाज्यङ्घ्रिखुमैधुमः शरद्धविः सप्तास्यासन् परिधयश्रीः सप्तसमिधाः कृताः देवा यद्यन्तन्वाना अबध्नन् पुरुषं पशुं जज्येन जज्यामयजन्त देवास्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्त यत्र पूर्वे साध्याः सन्ति देवाः अधिभ्यः संभृताः पृथिव्यैरसाच्च विश्वकर्मणः समवर्ततागरे तस्य यदुपष्टाविदधरूपमेति तन्मर्तस्य देवतुपमा जानमग्रे वेदाहमेतं पुरुषं महान्तमद्वितीयवर्णन्तमसः परस्तात् तमेव विदितुमाति मृत्युमेति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तरजायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरास्तस्मिन् हतस्थुर्भुवनानि विश्वम् जो देवेभ्य आदपति जो देवानां पुरोहितः पूर्वो जो देवेभ्यो जातो नमो रुचाय ब्रह्मये रुचां ब्रह्मं जनयन्तो देवा अग्रे तदब्रुवन् यस्तु वैवं ब्राह्मणो विद्यात् तस्य देवा आसन्वशे श्रीश्च ते लक्ष्मीश्च पत्न्या वहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनव्याताम् इष्णान्निखाणामोह्म ईखाण सर्वलोकम् ईखाण हरिः ॐ आशुः शेषानो वृषभो नाभीमो घनः क्षोभणश्च रेखाणीनाम् सङ्क्रन्दनो निमिष एकवीरः शतगुं सेना अजयत्सखमिन्द्रः सङ्क्रन्दनेन निमिषेण जिष्णुना जुतुकारेण दुश्यवनेन धृष्णुना तदिन्द्रेण जयत तत्सहतुवञ्जुधो नर इखुहस्तेन वृष्णां स इखुहस्तैः सनिखाङ्गिभिर्वशी सद्गुसृष्टा सायुध इन्द्रो गणेन सृष्टायुत्सोमपा बाहुषर्ध्युग्रधन्वा प्रतिहिताभिरस्ता व्रेहसुपते परिदीया रथेन रक्षोहामितराम् अपबाधमानाः प्रभञ्जन् सेनाः प्रमृणो जुधा जयन्नस्माकमेद्य वितारथानाम्
वालाविजयायस्थावीराः प्रवीराः सहस्वान्वाजी सहमान उग्राः अभिवीरो अभिसत्वा साहोजा जैत्रमिन्द्ररथमादिष्ठगोवित गोत्रभिदङ्गो वेदं वज्रबाहुञ्जयन्तमजमप्रामृणन्तमोजसा इमग्गुं सजाता अनुवीर यधुवामिन्द्रग्गुं सखायो अनुसग्गुं रभद्वाम् अभिगोत्राणि सहसा गाहमानोदयो वीराः शतमान्योरेन्दुराः दुश्यावानाः प्रेतानाघाटजुधियोऽस्माकग्गुं सेना अवतुपुरायुत्सो इन्द्र आसान्नेता व्रेहल्पतिर्दक्षिणा जज्ञाः पुरा एतुसो महादेवसेनानामभिभञ्जतीनां जयन्तीनां मरुतो जन्तुपगरम् इन्द्रस्य वृष्णो वरुणस्य राज्ञ आदित्यानां मरुताग्मुषर्धा उग्रम् महामनसां भुवनच्यवानां घोघो देवानां जयतामुदस्थात् उद्धारिखायामघोवन्नायुधान्युत्सत्वानां मामकानां मनांसिम् उद्वृत्राहन्वाजीनां वाजिनान्युद्रथानां जयतां जन्तु घोषाः अस्माकमिन्दुराः समृते खुद्वाजे खुस्माकञ्जा इखावस्ता जयन्तु अस्माकं वीरा उत्तरे भवन्तु अस्माम् उदेवा अवता हवेखुवमीघाञ्चित्तं प्रतिलोभयन्ति गृहाणाङ्गान्यपवे परेहि अभिपरेहि निर्दहर्षुशोकैरन्धेनामितरास्तमसा सचन्ताम् अवसृष्टा परापत शरव्ये ब्रह्मसद्गुंषिते गच्छामितरान् प्रपद्य सुबमामीघां कञ्चनोच्छिखः प्रेता जयता नर इन्द्रो वः शर्म यच्छतु उग्रावाः सन्तु बाहवो नाधृग्या यथा सथ असौजासेना मरुतः परेखामभियैति न ओजसा स्पर्धमानां ताङ्गुहततमसा पव्रतेन जधामि अन्यो अन्यन्न जानन् यत्र बाणाः सम्पतन्ति कुमाराभिशिखा इव तन्न इन्द्रो बृहस्पतिरादितिः शर्म यच्छतु विश्वाः शर्म यच्छतु मर्माणि देवर्मणाच्छादयामि सोमस्तुवाम् राजामृतेनानुवस्ताम् उरोर्वरेयो वरुणस्ते कृणो तु जयन्तन्त्वानुदेवा मदन्तु हरिः ॐ मा बिभ्राट् बृहत्पिबतु सौम्यं मधुवायुर्दधज्ञपता बभिर्हृताम् वातजूतो यो अभिरक्षत्मना प्रजाः पुबोखपुरुधा विराजति उदुत्यञ्जातवेदसां देवं वहन्ति केतवः दृशेप्ष्वाय सूर्यम्
येनापावकयक्षसा भूरण्यन्ताञ्जनान् अनुत्वं वरुणपशयासि दैव्यां वदवर्जु आगतगुंवरथेन सूर्यतुवाचां मधुवाजयज्ञं सामाञ्जाथे तं प्रत्नथायाम्बेनश्चितरं देवानां तं प्रत्नथा पूर्वथा विश्वाधे माथा ज्येष्ठतादिम्बरिखदग्सुवर्वेदम् प्रतीचीनं वृजनन्दो हसे ध्वनिमाशोञ्जयन्तमनुया सुवृद्धसे अयम्बेनश्चोदयत्प्रश्निगर्भा ज्योतिर्जरायुरजसो विमाने इममपाग्मुसाङ्गमे सूर्यस्य यशेषोन्न विपरामतिभिरिहान्ति चित्रान् देवानामुदगादानि काञ्चक्षोर्मित्रस्य वरुणस्य गणेः आपराद्या वा पृथिवी अन्तरिक्षगुं सूर्य आत्मा जगतस्तस्थस्थूखश्च आन इडाभिर्विदधे सुषस्ति विश्वानरः सविता देव एतु अपि यथा जुबानो मत्सधानो विश्वाञ्जगदभिपितुवे मनीघं जातदिया कच्चभृतराहन्नुदगा अभिसूर्य सर्वान्तदेन्द्रते वशे ताराणिर्विश्वाधारे शतो ज्योतिःक्रीडसि सूर्य विश्वमाभासिरोचनां तत्सूर्यस्य देवत्वान्तान्महित्वां मदीयां कर्तोर्विदधग्गुं सञ्जभार जदेदयुक्ता हरिताः सधस्था दाद्रात्रिवासस्तनुते सीमस्मै तान्मित्रस्य वरुणस्याभिचक्षे सूर्यो रूपं कृणुते दियो रूपस्थे अनन्तमन्यदृषस्य पायाः कृष्णमान्यद्धरिताः सम्भरन्ति वण्महाम् असि सूर्यवडादित्यमहाम् असि महस्ते सतो महिमापनस्य तेद्धा देवमहाम् असि वत्सूर्यश्रवसामहाम् असि सतरा देवमहाम् असि मह्ना देवानामसृज्यः पुरोहितो विभुज्योतिरदाभ्यां श्रायन्त इव सूर्यं विश्वे देन्द्रस्य भक्षत वसूनि जाते जनमान ओजसा प्रतिभागन्नदीधिमम् अधिया देवा उदिता सूर्यस्य निरग्गुं सहसा विवृता निरवद्यात् तन्नो मित्रवरुणो मामहन्तामदितिः सिन्धुः पृथिवी उदद्यौः आकृष्णेन रजसा वर्तमानो निवेशयन्नमृतं मर्त्यञ्च हिरण्येन सविता रथेन देवो जातिभुवनानि पश्यन् हरिः ॐ नमस्ते रुद्रमन्यवौतो तैखवे नमः बाह्व्यामुतते नमः जाते रुद्रशिवा धनुरघोरा पापकाशिनी तया नस्तन्नुभाषन्तमया गिरिशन्ताभिचाकशीः जामिखं गिरिशन्तास्ते विवर्गस्तवे शिवाङ्गिरतां गुरु माहि गुंसेः पुरुषं जगत् शिवेन वचसा तु वा गिरिशाच्छावदामसि यथा नः सर्वमिज्जगदयक्ष्मग्गुं सुमना असत्
अद्यवोचादधिवक्ता प्रथमो दैव्योऽभिखग अहिंश्च सर्वाञ्जं भयं सर्वाश्च जातु धान्यो धराचीः पराशुभम् असौजस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः जे चैनग्गुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैखाग्हेड इमहे असौजो सर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृश्रन्नुदहार्यः सदृष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुखे अधोजे अस्य सत्वानोऽहं तेभ्यो करान्नमः प्रमुञ्च धन्वानस्तु बामुभयोरात्न्योर्जाम्मोजाश्च ते हस्तैखवः पराता भगवो बप विजयं धनुः कपर्दिनो विशाल्यो वाणवाम् उत अनेशान्नस्य जा इखव आभूरस्य निखङ्गधिः जाते हेतिर्मी दृष्टमस्ते बभूवते धनुः तयास्मान् विश्वात्स्तुवामक्ष्मया परिभुज परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अधो जयिभूस्तवारे अस्मान्निधेहिताम् अवदत्याधानुष्ठभाग्योङ्गदाहराक्षसते खुदे निषिर्य शल्यानां मुखा शिवो नः सुमना भव नमस्त आयुधाय नातताय धृष्णवे उवाभ्यामुतते नमो बाहुव्यान्तव धन्वने मानो महान्तमुतमानो अर्भकं मानौक्षान्तमुतमानौक्षितम् मानो वधेः पितरं मोतमातरं मानः प्रियास्तान्वोर्दुररीरिखः मानस्तु केतनये मान आयुखिमानो गोखुमानो अश्वैखुरीरिखः मानो वीराणुदुरभामिनो वधीरे हविखुमन्तः सदमितुबाहवामहे नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः शक्पिञ्जराय द्विखीमते पथीनां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो बभ्रुषाय व्याधिनेन्नानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तथायिने क्षेतुराणां पतये नमो नमः सूताय हन्त्यै वनानां पतये नमो नमो रोहिताय स्थवृक्षा नमो रोहिताय स्थपतये वृक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृताय औषधीनां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः उच्चैर्घोषाय क्रन्दयते बत्तीनां पतये नमो नमः कृष्णाय तया धावते सुत्वानां पतये नमो नमः सहमानाय निव्याधीन आव्याधिनीनां पतये नमो नमो निखाङ्गिणे गगुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निखङ्गिणाय भुधिमते तस्कराणां पतये नमो नमः श्रीगायभ्यो जिघांसद्भ्यो उष्णतां पतये नमो नमो सीमद्भ्यो नक्तञ्चरद्भ्यो विकृन्तानां पतये नमः नम उष्णीखिणे गिरिचराय कुलुञ्चानां पतये नमो नम इघुमद्भ्यो धन्वायुश्च वो नमो नम आधन्वानेभ्यः
प्रतिदधानेभ्यश्च वो नमो नम आयच्छद्भ्यो सिद्धभ्यश्च वो नमो नमो विसृजद्भ्यो विदितभ्यश्च वो नमो नमः स्वपद्भ्यो जागृतभ्यश्च वो नमो नमः शयानेभ्य आसीनेभ्यश्च वो नमो नमस्तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो श्वेभ्यो स्वपतिभ्यश्च वो नमो नम आभ्यादिनीभ्यो विविधयन्तीभ्यश्च वो नमो नमो गणाभ्यस्त्रिगुंहतीभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमो रथिभ्यो अरथेभ्यश्च वो नमो नमः क्षत्रिभ्यः संग्रहीतृभ्यश्च वो नमो नमो महद्भ्यो अर्भगेभ्यश्च वो नमः नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमो निखादेभ्यः पुञ्जुष्ठेभ्यश्च वो नमो नमः श्वानिभ्यो मृगेभ्यश्च वो नमो नमः शुभ्यः स्वपतिभ्यश्च वो नमो नमो भवाय च रुद्राय च सर्वाय च पशुपतये च नमो नीलग्रीवाय च क्षितिकण्ठाय च नमः कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशयाय च शिपिविष्टाय च नमो मीरुष्टमाय चेखुमते च नमो ह्रस्वाय जब्बामनाय च नमो बृहते जब्बरेखीयसे च नमो वृद्धाय च सवृधे च नमो ग्र्याय च प्रथमाय च नम आशवे चाजिराय च नमः शीघ्र्याय च शीभ्याय च नम ऊर्म्याय च वस्वन्याय च नमो नादेयाय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पगल्लुभाय च नमो जघन्याय च बुध्न्याय च नमः सौभ्याय च प्रतिसर्जाय च नमो जाम्याय च क्षीम्याय च नमः शोक्याय च वसान्याय च नम उर्वर्ज्याय च खल्याय च नमो वन्याय च कक्षाय च नमः श्रवाय च प्रतिश्रवाय च नम आशुखेणाय च सुरथाय च नमः शूराय च बभेदिने च नमो बिल्मिने जगवचिने च नमो वर्मिणे जब्बरूथिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रवृषाय च नमो निखाङ्गिणे चेखुधिमते च नमस्तीक्ष्णे खवे चायुधिने च नमः स्वायुधाय च सुहन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः कोल्याय च सरस्याय च नमो नादेयाय च वैशन्थाय च नमः कूप्याय च वट्याय च नमो वेघ्र्याय च तप्याय च नमो मेघ्याय च विद्युत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रेक्म्याय च नमो वास्तव्याय च वास्तुभाय च नमः सोमाय च रुद्राय च नमस्तामराय च अरुणाय च नमः शङ्गवे च पशुपतये च नमो उग्राय च भीमाय च नमो उग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवाय च मयो भवाय च नमः शङ्कराय च मयस्कराय च नमः
पार्श्याय च वार्ष्याय च नमः प्रतरणाय चोत्तरणाय च नमस्तीर्थ्याय च कूल्याय च नमः शक्ष्याय च फेन्याय च नमः सिकत्याय च प्रभाष्याय च नमः किग्गुंशीलाय च क्षयणाय च नमः कापर्दिने च पुलस्ताय च नम हिरण्याय च प्रपथ्याय च नमो व्रजाय च गोष्ठ्याय च नमस्तल्प्याय च गेष्ट्याय च नमो हृतज्याय च निवेक्ष्याय च नमः काट्याय च वरिष्ठाय च नमः सुख्याय च हर्त्याय च नमः पाग्सव्याय च रजस्याय च नमो लोप्याय चोल्लप्याय च नम ऊर्व्याय च सूर्व्याय च नमः पर्णाय च पर्णसदाय च नम उद्गुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नम इक्षुकृतभ्यो धनुष्कृतभ्यश्च वो नमो नमो वः कीरिकेभ्यो देवानागुंहृदयेभ्यो नमो विष्णुवतकेभ्यो नमो विक्षिणतकेभ्यो नम अनिर्हतेभ्यः द्रापे अन्धस्पते दर्द्रनीललोहित आसां प्रजानां मेघां पशूनां वैर्मारोङ्मोचनः किञ्चन ममत इमा रुद्राय तवसे कपर्दिने क्षयद्वीराय प्रभरामहे मतिः यथा समद्विपदे जादुपदे विश्वां पुष्टङ्ग्रामे अस्मिन्ननातुरम् जाते रुद्रशिवा तनुः शिवा विश्वाहा भेखजी शिवा रुतस्य भेखजी तया नो मृडजीवसे परिणो रुद्रस्य हे त्रिवृणक्तु वार्तुवेखस्य दुर्मतिरघायोः अवस्थिरा माघवद्भ्यस्तानुभामीनुवस्तोकाय तनयाय मृडम् मे धृष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकम् बिभ्रता गाहि विकीर्द्रविलोहित नमस्ते अस्तु भगवः जास्ते सहस्रगुं हेतयो नियमसमान्निबन्तु ताः सहस्राणि सहस्रशो बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि असङ्ख्याता सहस्राणि जय रुद्रा अधिभूम्यां ते खाग्सहस्रयोजने वधन्वानि तन्वसि अस्मिन्महत्यर्ण्यवेन्तरिक्षे भवा अधिम् ते खाग्सहस्रयोजने बधन्वानि तन्वसि नीलग्रीवाः शितिकण्ठादिवग्गुं रुद्रा उपसृताः ते खाग्सहस्रयोजने बधन्वानि तन्वसि नीलग्रीवाः शितिकण्ठाः सर्वा अधः क्षमाचराः ते खाग्सहस्रयोजने बधन्वानि तन्वसि जय वृक्षे खुशकपिञ्जरा नीलग्रीवाभिलोहिताः ते खाग्सहस्रयोजने वधन्वानि तन्मसि जय भूतानामधिपतयो विशिखासः कापर्दिनः ते खाग्सहस्रयोजने वधन्वानि तन्मसि जय बधां पथिरक्षय ऐलवृदा आयुर्जुधः ते खाग्सहस्रयोजने बधन्वानि तन्मसि जय तीर्थानि प्रचरन्ति श्रीकाहस्तानि खङ्गिणः ते खाग्सहस्रयोजने बधन्वानि तन्मसि जेन्नेखु विविदयन्ति पात्रे खुपिवधो जनान्नम् ते खाग्सहस्रयोजने वधन्वानि तन्मसि एतावन्तश्च भूयाग्मुंसश्च दिशो रुद्राव्यतस्थिरे ते खाग्सहस्रयोजने वधन्वानि तन्मसि नमोऽस्तु रुद्रेभ्यो जयति विजेखाम्बरिखमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचीर्दशोदिचीर्दशोर्ध्वाः
तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जान्धुमो जश्चनो द्वेष्टितमेघाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जेऽन्तरिक्षे जेखाम्बातैखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशो दिचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जान्धुमो जश्चनो द्वेष्टितमेघाञ्जम्भे दद्मः नमोऽस्तु रुद्रेभ्यो जे पृथिव्यां जेखामन्नमिखवः तेभ्यो दश प्राचीर्दश दक्षिणा दश प्रतीचिर्दशो दिचिर्दशोर्ध्वाः तेभ्यो नमो अस्तु तेनो वन्तु तेनो मृडयन्तु ते जान्धुमो जश्चनो द्वेष्टितमेघाञ्जम्भे दद्मः हरिः ॐ मा वयगुं सोमव्रते तपमनस्तानुखो बिव्रतः प्रजावन्तः सचेमहिम् एकते रुद्रभागाः सहस्राम्बिकया ताञ्जुखसुबाहैखते रुद्रभाग आहुस्ते पशुः अपरुद्रमदेमज्जवदेवान्त्रम्बकं जधानो वस्यसस्करदियधानः श्रेयसस्करदियधानो व्यवसाययात् भेखजमसि भेखजङ्गवेश्वाय पुरुखाय भेखजम् सुखं मेघाय मेख्यै त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनादितो मुक्षीयमामुतः एतत्ते रुद्रावसन्धे न परो मुजवतोतिः अवततधन्वापि नाकावसः कृत्तिवासा अहिगुंसन्नः शिवोतिः त्रायुखं जमदग्नेः कश्यपस्य त्रायुखं जद्देवे कुत्र्यायुखं तन्नो अस्तु त्रयायुखं शिवो नामासि सुबधिस्ते पिता नमस्ते अस्तु मामाहिगुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्तुवाय सुवीर्याय हरिः ॐ मा उग्रश्च भीमश्च दुवान्तश्च धुनिश्च सा संवाश्चाभियुगवाजभिक्षिपः स्वाहा अग्निगुं हृदयेन शानिगुं हृदयाग्रेण पशुपतिं कृष्णहृदयेन भवञ्जग्नम् सर्वं मदस्नाभ्यामीशानं मन्युनामहादेवमन्तः परेशव्येनो गुरान् देवं वनिष्ठुना वसिष्ठहनुः शिङ्गीनि घोष्याभ्याम् उग्रं लोहितेन मित्रगुं सौवृत्येन रुद्रं दौवृत्येनेन्द्रं प्रक्रीडेन मरुदोबलेन सात्यान् प्रमुदा भवस्य कण्ठ्यगुं रुद्रयान्तः पार्श्वं महम् देवस्य जकृच्छ्रवस्य वनिष्ठुः पशुपतेः पुरीतत् हरिः ॐ मा वाजश्च मे प्रसवश्च मे प्रयतश्च मे प्रसीदश्च मे धीतश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रवश्च मे श्रुतिश्च मे ज्योतिश्च मे स्वश्च मे जज्येन कल्पन्ताम् प्राणश्च मे पानश्च मे व्यानश्च मे सुश्च मे चित्तञ्च आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च मे जज्येन कल्पन्ताम् ओजश्च मे सहश्च आत्मा च मे धनुश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थीनि च मे भरुङ्घि च मे
शरीराणि च म आयुश्च मे जरा च मे जज्येन कल्पन्तां ज्येष्ठियं च म आधिपत्यं च मे मन्युश्च मे भामश्च मे मश्च मे वश्च मे जयमा च मे महिमा च मे बरिखिमा च मे वारिमा च मे प्रतिमा च मे बरिखिमा च मे द्राघिमा च मे वृद्धं च मे वृद्धिश्च मे जज्येन कल्पन्ताम् सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे विश्वं च मे माश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिह्यमाणं च मे सूक्तं च मे सुकृतं च मे जज्येन कल्पन्ताम् ऋतं च मे वृतं च मे यक्ष्मं च मे नामयच्च मे जीवादुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे सुखं च मे शयनं च मे सुखाश्च मे सुदिनं च मे जज्येन कल्पन्ताम् जन्ता च मे धर्ता च मे क्षेमश्च मे धृतश्च मे विश्वं च मे माश्च मे संविच्च मे ज्ञातरं च मे सूश्च मे प्रसूश्च मे सीरं च मे लयश्च मे लयश्च मे जज्येन कल्पन्ताम् शञ्च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सौमनवश्च मे भगश्च मे द्रविणं च मे भद्रं च मे श्रेयश्च मे वसीयश्च मे जशश्च मे जज्येन कल्पन्ताम् ऊर्क्ष मे सोनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सगदश्च मे सपीदश्च मे क्रेखश्च मे वृष्टिश्च मे जैतरं च म औद्भिद्यं च मे जज्येन कल्पन्ताम् रायश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभु च मे प्रभु च मे पूर्णं च मे पूर्णतरं च मे कुयवं च मे क्षितं च मे नं च मे शुच्च मे जज्येन कल्पन्ताम् वित्तं च मे विद्यं च मे भूतं च मे भवह्यच्च मे सुगं च मे सुपथियं च मारिद्धं च मारिद्धिश्च मे कृप्तं च मे कृप्तिश्च मे मातुश्च मे सुमातुश्च मे जज्येन कल्पन्ताम् व्रीहयश्च मे जावाश्च मे माखाश्च मे तिलाश्च मे मुदुगाश्च मे खल्वाश्च मे प्रियङ्गवश्च मे णवश्च मे श्यामाकाश्च मे नीवाराश्च मे गोधूमाश्च मे मसूराश्च मे जज्येन कल्पन्ताम् अश्मा च मे मृत्तिका च मे गिरयश्च मे पर्वताश्च मे सिगताश्च मे पर्वतयश्च मे हिरण्यं च मे यश्च मे श्यामं च मे लोहं च मे सीसं च मे द्रपु च मे जज्येन कल्पन्ताम् अग्निश्च मापश्च मे वीरुदश्च मौखधयश्च मे गृष्टपच्याश्च मे गृष्टपच्याश्च मे ग्राम्याश्च मे पशव आरण्याश्च मे वित्तं च मे वित्तिश्च मे भूतं च मे भूतिश्च मे जज्येन कल्पन्ताम् वसु च मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्थश्च म एमश्च म इतिया च मे गादिश्च मे जज्येन कल्पन्ताम् अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे पूखा च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे जज्येन कल्पन्ताम् मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे धाता च म इन्द्रश्च मे द्वष्टा च म इन्द्रश्च मे मारुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे जज्येन कल्पन्ताम् पृथिवी च म इन्द्रश्च मेऽन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे सामाश्च म इन्द्रश्च मे नक्षत्राणि च म इन्द्रश्च मे दीर्घश्च म इन्द्रश्च मे जज्येन कल्पन्ताम् अग्गुंषुश्च मे ऋषिश्च मे दाभ्यश्च मे धीपतिश्च म उपागुंषुश्च मे इन्द्रजामश्च म इन्द्रवायवश्च मे मैतरा वरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च मे जज्येन कल्पन्ताम्
आग्रायणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऐन्द्राग्नश्च मे महावैश्वदेवश्च मे मारुतवातीयाश्च मे निहुकेवाल्यश्च मे सावित्रश्च मे सारस्वादश्च मे पाक्तनीवादश्च मे हार्योजानश्च मे जज्येन कल्पन्ताम् सृजश्च मे जमसाश्च मे वायव्यानि च मे द्रोणकालश्च मे ग्राभाणश्च मे धीखाबाणे च मे पूतभृच्च आधवनीयश्च मे वेदश्च मे वरिश्च मे बभृतश्च मे स्वगाकारश्च मे जज्येन कल्पन्ताम् अग्निश्च मे घर्मश्च मे ऋगश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे देदश्च मे द्यौश्च मेऽङ्गुलयः शक्वरयो दीळश्च मे जज्येन कल्पन्ताम् वृताञ्च मारितवश्च मे तापश्च मे संवत्सरश्च मे होरात्रे ऊर्वष्ठीवे बृहद्रथन्तरे च मे जज्येन कल्पन्ताम् एका च मे तिस्रश्च मे पञ्च च मे सप्त च मे नव च म एकादश च मे नवदश च म एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च म एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च म एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे जज्येन कल्पन्ताम् चतुस्रश्च मेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेष्टाविंशतिश्च मे द्वात्रिंशच्च मे खट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे जज्येन कल्पन्ताम् त्रयविश्च मे द्वितीयवाट्च मे द्वितीयौही च मे पञ्चाविश्च मे त्रिवत्सश्च त्रिवत्सा च मे तृतीयवाट्च मे तृतीयौही च मे जज्येन कल्पन्ताम् पष्ठवाट्च मे पष्ठौही च म उक्षा च मे वशा च म ऋघवश्च मे वेहश्च मे नृवाश्च मे धेनुश्च मे जज्येन कल्पन्ताम् वाजाय स्वाहा प्रसवाय स्वाहा पिजाय स्वाहा क्रतवे स्वाहा वसवे स्वाहार्पदये स्वाहान्ने मुग्धाय स्वाहा मुग्धाय वैनगुंषिनाय स्वाहा विनगुंषिनान्त्यायनाय स्वाहान्त्याय भुवनाय स्वाहा भुवनस्य पतये स्वाहाधिपतये स्वाहा प्रजापतये स्वाहा इयन्तेराण्मित्राय जन्तासि जमन ऊर्जे तु वा वृष्ट्यै तु वा प्रजानां तु वाधिपत्याय आयुर्जज्येन कल्पतां प्राणो जज्येन कल्पतां चक्षुर्जज्येन कल्पतां श्रोत्रां जज्येन कल्पतां वाग्जज्येन कल्पतां मनो जज्येन कल्पताम् आत्मा जज्येन कल्पतां ब्रह्मा जज्येन कल्पतां ज्योतिर्जज्येन कल्पतां कुसुवर्जज्येन कल्पतां पृष्ठं जज्येन कल्पतां जज्यो जज्येन कल्पताम् स्तोमश्च जजुश्च ऋक्च साम च व्रेहश्च रथन्तरं च स्वर्देवा आगन्मा मृता अभूम प्रजापतेः प्रजा अभूम बेट् स्वाहा हरिः ॐ मारीचं वाचं प्रपद्ये मनो जाजुः प्रपद्ये साम प्राणं प्रपद्ये चक्षुः
श्रोतरां प्रापद्ये वागोजाः सहौजो मयि प्राणापानौ जन्मे छिद्राञ्चक्षुषो हृदयस्य मनसो वातितॄणां बृहस्पतिर्मे ददधातु शन्नो भवतु भुवनस्य यजस्पतिः भूर्भुवः स्वः कयानश्चिद्रा भुवदूति सदा वृधः सखा कया सजिष्ठयावृतां कस्तुभा सत्यो मदानामग्गुं हिष्ठो मत्सदन्धसः दृढाचिदारुजेब्बसु अभिखुणः सखीनामविता जर्तॄणां शतं भवास्यूतिभिः कया तु वन्न ऊतियाभिभ्रमन्दसे वृखन्न कयास्तो तृप्य आभर इन्द्रो विश्वस्य राजति शन्नो अस्तु द्विपदे शञ्चतुपदे शन्नो मित्रः शम्बरुणः शन्नो भवतु वर्जमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः शन्नो वातः पवतां शन्नस्तपतु सूर्यः शन्नः कानिकरदेवः पर्जन्यो अभिवरेखतु अहानिशं भवन्तु नः शग्गुं रात्रिः प्रतिधीयताम् शन्न इन्द्राग्नि भवतामवोभिः शन्न इन्द्रावरुणाराधव्याम् शन्न इन्द्रापूखणवाजसातौ शमिन्द्रा सोमा सुविताय संज्योः शन्नो देवीरविष्टय आपो भवन्तु पीतये संज्योरविस्रवन्तु नः स्योना पृथिविनो भवान्धृक्षरा निवेशनी गच्छानः शर्म सप्रथाः आपोष्ठामयो भुवस्तान ऊर्जे दधातनो महेरणाय चक्षसे जो वः शिवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथ आपूजन यथा च नः द्यौः शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि धृते दृग्गुं हमामित्रस्यमा चक्षुषा सर्वाणि भूतानि समीक्षन्ताम् मित्रस्याहं चक्षुषा सर्वाणि भूतानि समीक्षे मित्रस्य चक्षुषा समीक्षामहे धृते दृग्गुं हमाजोक्ते सन्दृढिजिव्यासाञ्जोक्ते सन्दृढिजिव्यासम् नमस्ते हरसे शोचिखे नमस्ते अस्वर्चिखे अन्यास्ते स्मत्तपन्तु हेतयः पावको अस्मव्यग्गुं शिवो भव नमस्ते अस्तु विद्युते नमस्ते नवे नमस्ते भगवन्नस्तु जतः स्वाहा समीहसे जतो जतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः सुमित्रियान आपवोखधयः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान्द्वेष्टिजञ्जवयन्दुःखमः तच्चक्षुर्देवहितं पुरस्तात् शुक्रमुच्चरत पश्येमो शरदः शतं जीवेमो शरदः शतगुं शृणुयामो शरदः शतं प्रब्रवामो शरदः शतमदीनाः स्यामो शरदः शतं भूयश्च शरदः शतात् हरिः ॐ स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु पयः पृथिव्यां पय ओषधीभूपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रदिशः सन्तु मह्यम्
विष्णोरराटमसि विष्णोः स्वनप्त्रे स्थो विष्णोः स्युरसि विष्णोर्ध्रुवोऽसि वैष्णवमसि विष्णवे त्वा अग्निर्देवता वातो देवता सूर्यो देवता चंद्रमा देवता वसवो देवता रुद्रः देवता द्वितीया देवता मरुतो देवता विश्वे देवा देवता बृहस्पतिर्देवतेन्द्रो देवता वरुणो देवता। ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाय नमः। सर्वभूतदमनाय नमो मनोन्मनाय नमः। अघोरेभ्योऽथ घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवोम्। शिवो नामासि सुबधिस्ते पिता नमस्ते अस्तु मामा हिग्गुंसीः निवर्तयाम्यायुखेन्नाद्याय प्रजननाय रायस्पोखाय सुप्रजास्तुवाय सुवीर्याय। विश्वानि देव सवितर्दुरितानि पराशुभ भद्रन्तन्न आशुभ। द्यौः शान्तिरान्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ओम सर्वेखां वैखा वेदानाग्मुरसो यत्सामो सर्वेखा मे वैनामे तद्वेदानाग्मुरसेनाभिखिञ्चति। ओम शान्तिः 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 सुशान्तिर्भवतु। ततः षडङ्न्यासः हरिः ॐ मामनो ज्योतिर्जुखाता माजस्य बृहस्पतिर्नामिमन्तानो तु वरिष्ठाञ्जन्यग्गुं समिमन्दधातु। विश्वे देवासह्यमादयन्तामों प्रतिष्ठ ॐ हृदयाय नमः। अबोध्यग्निः समिधायनानां प्रतिधेनुमिवायति मुखासं यव्वा इव प्रभयामुज्जिहानाः। प्रभानवः सिद्रते नाकमच्छौं शिरसे स्वाहा। मूर्धानां देवो वरतिं पृथिव्या वैश्वानरमृत आजातमग्निं। कविगुं सम्राजमतिथिं जनानामासन्नापात्रं जनयन्त देवाः शिखयैव खट। ॐ मर्माणि ते वर्मणाच्छादयामि सोमस्त्वा राजामृतेनानुवस्ताम्। उरोर्वरे वरुणस्ते गृणोतु जयन्तन्त्वानुदेवा मदन्तु। ॐ कवचाय हुम्। विश्वपात चक्षुरुत विश्वतो मुखो विश्वतो बाहुरुत विश्वतस्पात सम्बाहुव्यान्धमति सम्पतत्रैर्द्या वा भूमि जनयन् देव एकः। ॐ नेत्रत्रयाय वौघट। मानस्तो केतनये मान आयुखिमानो गोखुमानो अश्वेखुरीरिखः मानो वीरानुद्रभामिनो वधीरे हविहुमन्तः सदमित्वा हवामहे। ॐ स्त्रियाय फट। ततः हस्तौ बद्ध्वा ध्यानं कुर्यात्। ध्याये नित्यं महेशं रजतगिरिनिभं चारुचन्द्रावतंसं रत्नाकल्पोज्ज्वलाङ्गं परशुमृगवराभीतिहस्तं प्रसन्नम्।
पदुमासीनं समन्तादिस्तुतममरगणैर्व्याघ्रकृत्यं वसानं विश्ववादियं विश्ववन्द्यं निखिलभयहरं पञ्चवक्त्रं त्रिनेत्रम्। हस्ते जलमादाय अनेन कृतेन रुद्रीपाठाख्येन कर्मणा भगवान् साम्ब सदाशिव श्री महाकालेश्वर महादेवः प्रीयतान्न मम। ओम तत्सद शिवार्पणमस्तु। बोलिए शंकर भगवान की जय।